अथ नीलासूक्तम्। ॐ नीलां देवीगुं शरणमहं प्रपद्ये। स्तोमस्त्रयस्त्रिपुंशे भुवनस्य पत्नी विवस्वद्वाते अभिनो गृणाहि। घृतवती सवितराधिपत्येः पयस्वतीरन्तिराशानो अस्तु। ध्रुवादिशां विष्णुपत्न्यघोरास्येषा न सहसो या मनोता। बृहस्पतिर्मातरिष्वोत वायुः सन्धुवाना वाता अभिनो गृणन्तो। विष्टम्भो दिवो धरुणः पृथिव्या अस्येषा न जगतो विष्णुपत्नी। विश्वव्यचा इषयन्ते सुभूतिः शिवानो अस्त्वदितिरुपस्थे। विष्णुपत्न्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीला प्रचोदयात्। हर्यमणं बृहस्पतिमिन्द्रं दानाय चोदया। वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाजिनम्। सोमगुं राजानं वरुणमग्निमन्वारभामहे। आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम्। देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यागुं सरस्वत्यै वाचो यन्दुर्यन्त्रेणाग्नेस्त्वा साम्राज्येनाभिषिञ्चामीन्द्रस्य बृहस्पतेस्त्वा साम्राज्येनाभिषिञ्चामि। निषसादधृतो व्रतो वरुणः पस्त्वास्त्वा साम्राज्याय सुक्रतुः। देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि। देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि। देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियै यशसे बलायाभिषिञ्चामि। ॐ शान्तिः शान्तिः शान्तिः।